ज्येष्ठो भूर्धर्मयोगो महामखः नक्षत्रनिर्नक्षत्रे क्षमक्षामः समीरणः यज्ञयुज्यो महेजश्च क्रतुसत्रंसतां गतिः सर्वदर्शिभूतात्मा सर्वज्ञो ज्ञानमुत्तमम् सुहृदः सुमतः सूक्ष्मः सुघोषः सुपदस्फुरद मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत वत्सलो वत्सलो वत्सेरत्नगर्भो धरेश्वरः धर्मगुप्धर्मकृद्धर्मे सदसक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः भवस्तिदेवि सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देववृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यपुरातनः शरीरभूतवृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमवो मृतमः सोमः पुरुषित्पुरुषोत्तमः विनयो जय सत्यसन्धो दाशारः सात्वतां पतिः जीवो